वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। समन्वयाधिकरणस्य द्वितीयवर्णकस्य सिद्धान्तभागः ह्यः अस्माभिः आरब्धः आसीत्। तस्यैव किञ्चिदिव स्मरणं कृत्वा अद्यतनम् अंशं पठामः। उपासना विषयक कार्यपराः वेदान्ताः इति पूर्वपक्षः। तेषां मते उपासना अनुष्ठीयते चेत् किञ्चिद् अपूर्वं जायते, तच्च अपूर्वं मोक्षं जनयिष्यति। इदमेव अपूर्वं कार्यम् इति उच्यते, नियोगः इति च उच्यते। तथा च उपासनाजन्य अपूर्वजन्यः मोक्षः इति पूर्वपक्षिणा उक्तमासीत्। अस्माभिः सिद्धान्तिभिः कथम् अस्य मतस्य खण्डनं क्रियते इत्युक्ते मोक्षः इति यः पदार्थः वर्तते सः उपासना विषयस्य विधेः फलं न इति प्रथमतः उच्यते। उपासनाजन्यं यत् अपूर्वं वर्तते तादृश अपूर्वस्य फलं न भवति अयं मोक्षः। किमर्थम्? अस्माकं मोक्षः कीदृशः? स्वाभाविकम् अशरीरत्वं मोक्षः इत्युच्यते। तस्य तु नित्यत्वम् अकार्यत्वं वर्तते। तर्हि उपासनाजन्य अपूर्वजन्यत्वं मोक्षे न आयाति। अतः उपासना विषयस्य विधेः एतादृशः मोक्षः फलं न। किं तर्हि विधेः फलम् इत्युक्ते अविद्यापनयः फलम् इति वक्तुं शक्यते वा? उपासनाजन्यस्य अपूर्वस्य किं फलं? मोक्षः फलं न, तस्य नित्यत्वात्। अविद्यायाः अपनयः फलं भवतु वा इत्युक्ते तदपि न। अविद्यायाः अपनयः विद्यया क्रियते, तत्र उपासनाजन्यस्य अपूर्वस्य का अपेक्षा अस्ति इति उक्त्वा तदपि खण्डितम्। अस्तु, विद्योदयः एव फलं भवतु, उपासनाजन्यस्य अपूर्वस्य किं फलं? विद्योदयः फलं भवतु इति यदि उच्यते तर्हि तत्र समाधानमुक्तं सिद्धान्तिना श्रवण मनन निदिध्यासन संस्कार सहकृतं मनः एव आत्मदर्शने करणं भवति। तदर्थम् उपासनजनितः संस्कारः अपेक्षितः। तादृश संस्कार सहकृतं मनः विद्याम् उत्पादयति। अपूर्वस्य उपासनाजन्यस्य अपूर्वस्य तु तादृश विद्योत्पत्तौ अपि उपयोगो नास्ति इति अस्माभिः ह्यः निरूपितम्। तथा च उपासनाजन्यस्य अपूर्वस्य अमृतीभावं प्रति, मोक्षं प्रति, ब्रह्मभावं प्रति कथमपि कारणत्वं न आयाति। अतः अमृतत्वकामः उपासनाजन्यमपूर्वम् इदं मम कार्यम् इति न अवगन्तुं शक्नोति इति स्थितिः। अस्तु, उपासनाजन्य अपूर्वे कार्यत्वप्रतीतिः मास्तु, उपासनामेव कार्यत्वेन अवगच्छतु अमृतत्वकामः इत्युक्ते तत्र उच्यते तदर्थं विधेरपेक्षा नास्ति। तद्विषयकभावना प्रकर्षेण तद्विषयकः साक्षात्कारो जायते इति लोकसिद्धाव्याप्तिरियं विधिना इदं नैव बोधनीयमस्ति। अस्तु, अशरीरत्वरूपः मोक्षः ब्रह्मभावः जन्यो नास्ति, अतः सः उपासनाजन्य अपूर्वजन्योऽपि न भवति, उपासनाजन्योऽपि न भवति इति स्थितिः। तदानीं कश्चित् प्रश्नः कर्तुं शक्यते, एतादृशम् अमृतत्वं किमर्थं फलत्वेन उच्यते? वैकुण्ठलोकं प्रति गमनं, कैलासं प्रति गमनं, क्षीरसागरं प्रति गमनम्, इदमेव अमृतत्वं वक्तुं शक्यते खलु? आर्थवादिकम् अमृतत्वं पुराणेषु प्रसिद्धं वर्तते। तर्हि ब्रह्मभावं त्यजन्तु,
ब्रह्मभावं विनैव अन्यादृशं किञ्चित् अमृतत्वं यदि वक्तुं शक्येत, अमृतत्वं नाम किं स्वर्गलोकगमनम् इति उच्यते यदि, तर्हि तत्र तु उपासनाजन्यस्य पूर्वस्य अपेक्षा अस्ति। यतो हि उपासना इति काचित् क्षणिका क्रिया, सा क्षणद्वयं स्थित्वा नश्यति, अनन्तरम् अनेन तत्र गन्तव्यं खलु, तत्र सहकारी कारणं किं भवति इत्युक्ते उपासनाजन्यम् अपूर्वं भवति इति वक्तुं शक्यते। किन्तु तत्र वयं सिद्धान्तिनः वदामः ब्रह्मभावः अमृतत्वम् इति एकमेव मतम् अङ्गीकर्तुं शक्यते। ब्रह्मभावात् अन्यत् किमपि अमृतत्वम् आर्थवादिकं नैव स्वीकर्तव्यम् अस्ति। नापि विश्वजिन्यायेन स्वर्गः उपासनाजन्यस्य पूर्वस्य फलं भवितुम् अर्हति इति अन्ततो गत्वा ह्यः अस्माभिः दृष्टमासीत्। पश्यन्तु, अन्तिमां पङ्क्तिं ह्यस्तनीं पठामि, अर्थः स्पष्टः अस्ति। न च ब्रह्मभूयात् अन्यत् अमृतत्वम् आर्थवादिकं किञ्चिदस्ति येन तत्कामः उपासनायाम् अधिक्रियेत। ब्रह्मभूयम् इत्यस्य ब्रह्मभावः इत्यर्थः। ब्रह्मभूयात् अन्यत् इत्युक्ते ब्रह्मभावात् अन्यत् किमपि अमृतत्वमस्ति वा, वैकुण्ठलोकगमनम् इत्यादिकम् आर्थवादिकम्, अर्थवादेषु श्रुतम्। अयमेव रात्रिसत्रन्यायः इत्युच्यते। यत्र फलसङ्कीर्तनं नास्ति तत्र अर्थवादे यदि फलं श्रूयते तर्हि तद् फलत्वेन स्वीकर्तुं शक्यते इति रात्रिसत्रन्यायः अस्माभिः प्राग्दृष्टः। तर्हि आर्थवादिकं फलं भवतु, ब्रह्मभूयः ब्रह्मभूयात् अन्यत् किञ्चित् अमृतत्वमस्तु आर्थवादिकम् इति न च वाच्यम्। किञ्च विश्वजिन्यायेन तु स्वर्गकल्पनायां तस्य सातिशयत्वं क्षयित्वं चेति न नित्यफलत्वम् उपासनायाः। विश्वजिन्यायः इत्युक्ते कः न्यायः? यत्र किञ्चित् कर्म विहितं वर्तते किन्तु तस्य कर्मणः फलं न उक्तं वाक्येषु, तदानीं स्वर्गः फलत्वेन कल्प्यते। विश्वजिता यजेत इति वाक्यविहितं किञ्चित् कर्म वर्तते, तस्य कर्मणः अनुष्ठानेन कीदृशं फलं सिद्ध्यति इति तत्र सन्दर्भे तस्मिन् प्रकरणे नैव बोधितं वर्तते। अतः तत्र स्वर्गः फलत्वेन कल्प्यते। सः स्वर्गस्यात् सर्वान् प्रति अविशिष्टत्वात् इति भगवतः जैमिनेः एकं सूत्रं वर्तते। तर्हि विश्वजिन्यायेन उपासनायाः अपि स्वर्गफलकत्वम् अस्तु। उपासना अनुष्ठीयते चेत् अपूर्वं जायते, तच्च अपूर्वं कालान्तरे स्वर्गं जनयिष्यति इति स्वीक्रियताम् इत्युक्ते तदपि न। विश्वजिन्यायेन तु स्वर्गकल्पनायां तस्य स्वर्गस्य सातिशयत्वं क्षयित्वं चेति नित्यफलत्वम् उपासनायाः न स्यात्। भोः, अस्माकं मोक्षाख्यं फलम् अपेक्षितं खलु। मोक्षः इत्युक्ते परमपुरुषार्थः इति अस्माभिः ज्ञायते। मोक्षे परमत्वं वर्तते इत्युक्ते किं वर्तते? निरतिशयत्वे सति क्षयशून्यत्वम्। एतदपेक्षया अधिकः अतिशयः, एतदपेक्षया अतिशयः अतिशयितः आनन्दः अन्यत्र न भवेत्, अन्यथा अयमपि सातिशयः स्यात्। मोक्षः निरतिशयः वर्तते इत्युक्ते एतदपेक्षया उत्कृष्टं सुखम्, उत्कृष्टः आनन्दः अन्यत्र नास्ति इत्यर्थः। किञ्च तस्य क्षयशून्यत्वम् अप्यपेक्षितम् इति स्थितिः। निरतिशयत्वे सति क्षयशून्यत्वं मोक्षे परमत्वं। प्रकृते उपासनाजन्यस्य अपूर्वस्य मोक्षाख्यं फलमुच्यते वा स्वर्गः फलमुच्यते वा? मोक्षाख्यं फलं नैव भवितुम् अर्हति मोक्षस्य नित्यत्वात् इति उपपादितम्। तदानीं केनचित् प्रश्नः कृतः, स्वर्गः फलं कल्प्यताम्, स्वर्गस्य फलत्वेन कल्पना कर्तुं शक्यते विश्वजिन्यायम् अनुसृत्य इत्युक्ते उच्यते तर्हि स्वर्गः कल्प्यतां किन्तु तस्य नित्यत्वं तु न आयाति। स्वर्गः सर्वोऽपि कृतकत्वात् जन्यत्वात् अनित्यः एव। सातिशयत्वं क्षयित्वं चेति दोषद्वयम् आयाति इति स्थितिः। विश्वजिन्यायेन तु स्वर्गकल्पनायां तस्य सातिशयत्वं क्षयित्वं चेति न नित्यफलत्वम् उपासनायाः इति एतावत्पर्यन्तं पूर्वपक्षिणां खण्डनयुक्तयः उक्ताः। इतः परं निगमनं क्रियते। निगमनं वस्तुतः सरलम् अस्ति किन्तु वाक्यं दीर्घं वर्तते।
एकवारं वाक्यं पठामि, अनन्तरं खण्डशः अर्थं ज्ञातुं प्रयतामहे। पश्यन्तु, वाक्यम् एतादृशम् अस्ति। तस्मात् ब्रह्मभूयस्य अविद्यापिधान अपनयमात्रेण आविर्भावात् अविद्यापनयस्य च वेदान्तार्थ विज्ञानात् अवगतिपर्यन्तादेव संभवात् उपासनायाः संस्कार हेतुभावस्य संस्कारस्य च साक्षात्कारोपजनने मनस्साचिव्यस्य च मानान्तरसिद्धत्वात् आत्मेत्येवोपासीत इति न विधिः अपितु विधिस्वरूपोऽयम् इति वर्तते। पश्यन्तु, आत्मेत्यो आत्मा इत्येव उपासीत इति यद्वाक्यं वर्तते, अयं विधिः न, अत्र उपासना विषयकं कार्यं नैव प्रतीयते, किन्तु अयं विधिस्वरूपः अर्थवादः। एतद्विषये प्राक् निरूपितमस्ति, किन्तु अग्रे पंक्तिः पुनरपि आयाति, अतः तत्काले निरूपयामि। इदानीम् अस्माभिः किं ज्ञातव्यम् इत्युक्ते, ब्रह्मभूयस्य आविर्भावः कथम्? अविद्या तत्र आच्छादकत्वेन प्रतिबन्धकीभूता वर्तते। तस्य पिधानस्य, तस्य आच्छादनस्य अपनयः क्रियते चेत् स्वप्रकाशं ब्रह्मचैतन्यम् आविर्भवति। ब्रह्मभूयस्य अविद्यापिधान अपनयमात्रेण आविर्भावः, तत्र ब्रह्मभूयस्य उत्पादनार्थं किमपि कर्तव्यं नास्ति, प्रतिबन्धकस्य निवारणमात्रं कर्तव्यम् अस्ति। तत्र अपूर्वस्य काप्यपेक्षा नास्ति इति। उपासनाम् अनुष्ठाय तज्जन्यम् अपूर्वम् अपेक्षितम्, अपूर्वमस्ति चेदेव तत्र ब्रह्मभावस्य आविर्भावो भवति इति न मन्तव्यम्। ब्रह्मभूयस्य अविद्यापिधान अपनयमात्रेण आविर्भावात्। अस्तु, अविद्यापनयार्थम् उपासनाजन्यम् अपूर्वम् अपेक्षितं वा? तदपि नापेक्षितम् इति सिद्धान्तिना प्रागेव उपपादितम् अस्ति। तस्य इदं निगमनम्। अविद्या अपनयस्य च वेदान्तार्थ विज्ञानात् अवगतिपर्यन्तादेव संभवात्। वेदान्तो नाम उपनिषत्, वेदान्तार्थः ब्रह्म, तद्विषयकं यद्विज्ञानम् अवगतिपर्यन्तं ज्ञान अज्ञाननिवर्तकं ज्ञानं विवक्षितमस्ति। अवगतिपर्यन्तं ज्ञानं सन्वाच्यायाः इच्छायाः कर्म इति भाष्यकारैरपि लिखितं, तन्मनसि स्थापनीयम्। अविद्यापनयं प्रति किं कारणं? विद्यैव कारणं। किं विषयिणी विद्या? वेदान्तार्थ विषयिणी विद्या। तदेव उक्तम्, अविद्यापनयस्य च वेदान्तार्थ विज्ञानात् अवगतिपर्यन्तादेव संभवात् इति जातम्। इत्युक्ते ब्रह्मभावः अविद्यापनयमात्रेण भवति। अविद्यापनयः विद्यया क्रियते। कुत्रापि उपासनाजन्यस्य अपूर्वस्य अपेक्षा नास्ति इति निरूपणं प्रचलति इति स्मरन्तु, अन्यथा विषयः कुत्र गतः इति न स्मर्तुं शक्येत कदाचित्। अग्रे किं लिखितम्? उपासनायाः संस्कारहेतुभावस्य संस्कारस्य च साक्षात्कारोपजनने मनस्साचिव्यस्य च मानान्तरसिद्धत्वात्। इदं तेन उक्तमासीत्। उपासना विषयकं कार्यं प्रतीयते तात्पर्येण वेदान्तेभ्यः इति न अङ्गीकर्तुं शक्यते चेत् उपासनायामेव कार्यत्वप्रतीतिरस्तु। लोके यथा धात्वर्थस्य कार्यत्वेन प्रतीतिर्भवति, तद्वत् प्रकृतेपि उपासनायाः एव कार्यत्वेन प्रतीतिरस्तु इति प्रश्नः कृतः आसीत्। किन्तु तत्र उत्तरं किम् उक्तं? तत्र एतत् कथयितुं विधेरपेक्षा नास्ति, मानान्तरेण एव एतत् ज्ञातुं शक्यते। तद्विषयकं ध्यानं तत्साक्षात्कारं प्रति हेतुः इति लोके सिद्धः नियमः वर्तते इति प्रागुक्तं किल, तदत्र स्मर्तव्यं। पश्यन्तु, उपासनायाः संस्कारहेतुभावस्य मानान्तरसिद्धत्वात् उपासना अनुष्ठीयते चेत् संस्कारः तत्र मनसि उत्पद्यते। उपासनायाः संस्कारहेतुभावस्य, हेतुभावः नाम हेतुत्वं, संस्कारहेतुत्वम् उपासनायाः वर्तते इति बोधयितुं विधेरपेक्षा नास्ति, मानान्तरेण लौकिकेन एव अयं कार्यकारणभावः अवगन्तुं शक्यते। अस्तु, संस्कारस्य मनस्सहकारित्वम् अपि मानान्तरेण सिद्धं वर्तते। साक्षात्कारं जनयितुं मनः संस्कारम् अपेक्षते इति अयमपि अंशः मानान्तरेण सिद्धः वर्तते।
अतः वेदेन नैव बोधनीयो वर्तते। मानान्तरेण अवगतम् अर्थं वेदः बोधयेत् चेत् वेदस्य अनुवादकत्वलक्षणम् अप्रामाण्यं स्यात् इति स्थितिः यत्र स्मर्तव्या। तदेव अत्र उक्तम् उपासनायाः संस्कारहेतुभावस्य कोमा संस्कारस्य च साक्षात्कारोपजनने मनस्साचिव्यस्य च मानान्तरसिद्धत्वात् आत्मेत्येवोपासीत इति न विधिः किन्तु विधिस्वरूपोऽयम्। विधिस्वरूपः अर्थवादः इत्युच्यते। विधिवत् प्रतीयते किन्तु विधिरत्र नास्ति। विधिवत् प्रतीयते इत्युक्ते यतः विध्यर्थक प्रत्ययः तत्र दृश्यते अतः अत्र विधिः स्यात् इति शंका। विधिः स्यात् इत्युक्ते धात्वर्थ विषयकं कार्यं प्राभाकरमते विधि प्रत्ययस्य अर्थः कार्यपरत्वं स्यात् इति प्रतीयते किन्तु सिद्धान्तिभिः उच्यते अत्र विधिः नास्ति। अयं विधिस्वरूपः अर्थवादः। तस्य प्रसिद्धम् उदाहरणम् अस्माभिः प्राक् दृष्टम् अस्ति। जामिवा एतद् यज्ञस्य क्रियते यदन्वञ्चौ पुरोडाशौ उपांशुयाजमन्तरा यजति विष्णुरूपांशु यष्टव्यः अजामित्वाय इति तत्र वाक्यसन्दर्भः अस्ति। द्वौ पुरोडाशयागौ अव्यवधानेन अनुष्ठीयेते चेत् जामिता इति कश्चित् दोषो भवति। एतद्दोषपरिहारार्थं किं कर्तव्यम्? उपांशुयाजमन्तरा यजति इति वाक्यविहितं यत् कर्म वर्तते तद्वयोः पुरोडाशयागयोः मध्ये अनुष्ठेयम्। इदानीं व्यवच्छेदः आगतः अतः जामिता इति दोषो न भवति इति आशयः। किन्तु तत्र अग्रे कीदृशं वाक्यमस्ति? विष्णुः उपांशु यष्टव्यः प्रजापतिः उपांशु यष्टव्यः। यष्टव्यः इति तव्यप्रत्ययः वर्तते, विध्यर्थकतव्यप्रत्ययः वर्तते। तर्हि विष्णुरूपांशु यष्टव्यः इत्यत्र विधिरस्ति न वा इत्युक्ते मीमांसकैरुक्तं नास्ति। अयं विधिः न किन्तु विधिस्वरूपः अर्थवादः इति तैः निर्णीतमस्ति। तर्हि विष्णुः उपांशु यष्टव्यः इत्यत्र यद्यपि विध्यर्थकप्रत्ययः दृश्यते तथापि अस्माभिः भ्रान्तैर्न भवितव्यम्। यतोहि तद्वाक्यं कर्मविधायकं नास्त्येव, विधित्वं तत्र नाम इदं वाक्यं विधिवाक्यं न किन्तु अर्थवादवाक्यम् इति यथा मीमांसकैः निर्णीतं वर्तते तद्वत् प्रकृतेपि आत्मेत्येवोपासीत इत्यत्र विधिः नास्ति किन्तु विधिस्वरूपः अयम् इति भामतीकाराः लिखन्ति। पश्यन्तु, सर्वं मिलित्वा पठामि, अर्थः स्पष्टः स्यात् इति चिन्तयामि। तस्मात् ब्रह्मभूयस्य अविद्यापिधान अपनयमात्रेण आविर्भावात् अविद्यापनयस्य च वेदान्तार्थ विज्ञानात् अवगतिपर्यन्तादेव संभवात् उपासनायाः संस्कारहेतुभावस्य संस्कारस्य च साक्षात्कारोपजनने मनस्साचिव्यस्य च मानान्तरसिद्धत्वात् आत्मेत्येवोपासीत इति न विधिः अपि तु विधिस्वरूपोऽयम्। यथा उपांशुयाजवाक्ये विष्णुरूपांशु यष्टव्यः इत्यादयः विधिस्वरूपाः न विधयः इति तात्पर्यार्थः। एतावत्पर्यन्तं कथं कर्म ब्रह्मविद्या फलवैलक्षण्यसूचनेन पूर्वपक्षिणां खण्डनं जातम् इति आशयः प्रकटितः स्फुटीकृतः भामतीकारैः। इतः परं किञ्चित् पङ्क्तिव्याख्यानं वर्तते। तत्र भाष्ये किम् उक्तम् अस्ति इत्युक्ते श्रुतिस्मृतिन्यायसिद्धम् इत्युक्तम्। किं श्रुतिस्मृतिन्यायसिद्धम् अस्ति? पश्यन्तु, भाष्ये पङ्क्तिः इत्थं वर्तते। कर्म ब्रह्मविद्याफलयोर्वैलक्षण्यात् शारीरं वाचिकं मानसं च कर्म श्रुतिस्मृतिन्यायसिद्धं धर्माख्यम् इति वर्तते। इदानीं तस्य श्रुतिस्मृतिन्यायसिद्धम् इत्युक्तं तत्र का श्रुतिः उदाहृता वर्तते इत्युक्ते तत्र भामतीकाराः प्रदर्शयन्ति। तथा च श्रुतिः न वै सशरीरस्य सतः प्रिया प्रिययोरपहतिरस्ति अशरीरं वा वसन्तं न प्रिया प्रिये स्पृशतः इति श्रुतिः प्रदर्शिता।
न्यायः केन भाष्यभागेन प्रदर्शितः इति उच्यते। न्यायमाह अत एवेति अत एव अनुष्ठेय कर्मफल विलक्षणं मोक्षाख्यम् अशरीरत्वं नित्यम् इति सिद्धम्। अत्र कः न्यायः अस्ति इत्युक्ते स्फुटीकुर्वन्ति भामतीकाराः, यत् किल स्वाभाविकं तत् नित्यं यथा चैतन्यम्। इयं व्याप्तिः यत्र विवक्षिता अस्ति, यत् स्वाभाविकं तन्नित्यं यत् औपाधिकं तदनित्यम् इति। यत् किल स्वाभाविकं तन्नित्यं यथा चैतन्यं। स्वाभाविकं च इदं तस्मात् नित्यम्। इदं यत् अशरीरत्वं वर्तते, अयं यः मोक्षः वर्तते, इदं यत् कैवल्यं वर्तते, अयं यः अपवर्गः वर्तते, सः स्वाभाविकः ब्रह्मभावः जीवस्य स्वाभाविको वर्तते, न जन्यः नापि उपाधिवशादागच्छति। तर्हि यत् स्वाभाविकं तन्नित्यम् इति व्याप्त्यनुसारेण अशरीरत्वरूपः मोक्षः अपि स्वाभाविकः, तस्मात् सः नित्यः भवेत् इति न्यायः प्रदर्शितः अस्ति भाष्यकारैः। पश्यन्तु, न्यायम् आह अत एवेति यत् किल स्वाभाविकं तत् नित्यं यथा चैतन्यं। स्वाभाविकं च इदं तस्मात् नित्यम्। इदम् इत्युक्ते अशरीरत्वं। भाष्यं पश्यन्तु, अत एव अनुष्ठेय कर्मफल विलक्षणं मोक्षाख्यम् अशरीरत्वं नित्यम् इति सिद्धं भवति। तर्हि अशरीरत्वाख्यः यः मोक्षः सः नित्यः इत्युच्यते। अत्र किञ्चित् चिन्तनीयम् अस्ति। मोक्षः नित्यः इति उक्तं, किन्तु कैश्चित् दार्शनिकैः नित्यत्वं द्विविधम् उक्तम् अस्ति। किञ्चित् परिणामि नित्यं भवति, किञ्चित् कूटस्थ नित्यं भवति। अशरीरत्वं नित्यम् इति त्वया वेदान्तिना उक्तं, किन्तु अशरीरत्वं कूटस्थ नित्यं वा परिणामि नित्यं वा इति चिन्तनीयं खलु। तदर्थम् अग्रे भाष्यकारैरेव अयं विभागः प्रदर्शितः वर्तते। भाष्यं पठामि। तत्र किञ्चित् परिणामि नित्यं यस्मिन् विक्रियमाणेऽपि तदेव इदम् इति बुद्धिर्न विहन्यते इत्यादि निरूपणं चलति। अत्र एकः प्रसङ्गः लब्धः भामतीकारैः भेदाभेदवादस्य खण्डनार्थं। भास्करः भेदाभेदवादी, सः उपादान उपादेययोः भेदाभेदौ वर्तेते इति वदति। तस्य खण्डनं कर्तुम् एकः अवसरः प्राप्तः अस्ति भामतीकारैः। पश्यन्तु, भास्करः इति शङ्कराचार्येभ्यः अर्वाचीनः वर्तते, भामतीकारेभ्यः प्राचीनः वर्तते। भास्करेण तु तत्र तत्र शङ्करमतदूषणं कृतम् अस्ति। अतः दूषणस्य उद्धारार्थं भामतीकाराः यतन्ते। अयम् एकः सन्दर्भः लब्धः अस्ति भामतीकारैः यत्र भास्करमतं खण्डयितुं शक्यते। अतः प्रसङ्गागतः कश्चित् विचारः अत्र वर्तते। परिणामि नित्यत्वं कूटस्थ नित्यत्वं चेति नित्यत्वं द्विविधं। तत्रापि कूटस्थ नित्यत्वमेव वास्तविकं नित्यत्वं, परिणामि नित्यत्वं वास्तविकं नित्यत्वं न इति बोधयितुम् एकः अवसरः लब्धः। अतः प्रसङ्गात् एकः विचारः कृतः अस्ति, परे हि द्वयीं नित्यतामाहुः इत्यारभ्य। अयमेव सन्दर्भः साम्प्रदायिकगोष्ठिषु कटकहाटक भामती इति नाम्ना व्यपदिश्यते। यथा मया ह्यः उक्तं, भागम् इमम् उत्प्लुत्य अहम् अग्रे गच्छामि, कालान्तरे अस्य समन्वयार्थं प्रयासः क्रियते। अस्य विचारस्य पर्यवसानं कुत्र भवति इत्युक्ते कूटस्थनित्यत्वमेव पारमार्थिकं, न परिणामि नित्यत्वम् इत्यत्र विचारस्य वाक्यार्थविचारस्य पर्यवसानं भवति इति स्थितिः। अतः अहम् इदानीं पेज् द्वयं परित्यज्य अस्य विचारस्य निगमनवाक्यं पठामि। PDF मध्ये पेज् नम्बर् 119 19,100 इति पुटसङ्ख्या वर्तते। तत्र अस्य विचारस्य परिसमाप्तिः इत्थं कृता वर्तते, तस्मात् कूटस्थनित्यता एव पारमार्थिकी न परिणामि नित्यता इति सिद्धम्। पश्यन्तु,
अयं विचारः कथम् आरब्धः इति स्मर्तव्यं। तत्र अशरीरत्वं नित्यम् इति सिद्धम्। तच्च अशरीरत्वं परिणामिनित्यं वा कूटस्थनित्यं वा इत्युक्ते कूटस्थनित्यता एव एका पारमार्थिकी वर्तते, परिणामिनित्यता तु नित्यता एव न, किन्तु औपचारिकः प्रयोगः इति विचारेण लब्धः पर्यवसितः अर्थः वर्तते। तर्हि अशरीरत्वं कूटस्थनित्यमित्युच्यते। किं नाम तत् कूटस्थनित्यम् इति ज्ञायते वा इत्युक्ते तदर्थं किञ्चित् निरूपयामि। कूटस्थनित्यमित्यस्यैव अविकारी नित्यत्वम् इति अर्थः। यस्य परिणामः नैव भवति तत् कूटस्थनित्यम्। पदानां द्वेधा अर्थः वक्तुं शक्यते। प्रसिद्धम् एकम् अर्थम् अहं वदामि। सुवर्णकाराः यदा आभरणानि निर्मान्ति तदानीं सुवर्णशकलादिकं कस्मिंश्चित् पाषाणखण्डे उपरि स्थापयन्ति, उपरिष्टात् तेजस्संयोगं कुर्वन्ति। तत्र सुवर्णस्य तु तत्र किं द्रवत्वम् आयाति, अनन्तरं तस्य कृते आकारं दत्वा आभरणं निर्मान्ति इति स्थितिः। यस्य पाषाणखण्डस्य उपरि सुवर्णं स्थापयित्वा वह्निसंयोगः कृतः सः पाषाणखण्डः कूटस्थः इत्युच्यते। यद्यपि वह्निसंयोगः पाषाणखण्डेन सह अप्यस्ति, सुवर्णेन सह अप्यस्ति, तथापि परिणामः कस्य जायते? सुवर्णस्यैव जायते। इदम् अयं पाषाणखण्डस्तु अविकारी तिष्ठति, अतः कूटवत् तिष्ठति इति कूटस्थः इति व्यवहारः अस्ति। तर्हि इदं यत् अशरीरत्वं वर्तते, अयं यः ब्रह्मभावः वर्तते सः कूटस्थनित्यो वर्तते इति अस्माभिः ज्ञातव्यम्। व्योमवत् सर्वव्यापी इति अग्रे भाष्यकारैः इतोप्येकं विशेषणं दत्तम्। व्योमवत् सर्वव्यापी। इदानीं सर्वव्यापित्वं नाम किम् इति अस्माभिः ज्ञायते। सर्वगतत्वं। नैयायिकानां परिभाषा अस्ति सर्वमूर्तद्रव्यसंयोगित्वं विभुत्वम् इति, किन्तु वेदान्तिनां परिभाषा का? अत्यन्ताभाव अप्रतियोगित्वं। यस्य यत्किञ्चिन्निष्ठ अत्यन्ताभावप्रतियोगित्वं वर्तते सः विभुः न भवितुम् अर्हति। यस्य कुत्राप्यत्यन्ताभावो न वर्तते स एव विभुः। तर्हि अस्माकं मते विभुत्वं सर्वव्यापित्वं नाम किं? कुत्रापि तस्य अत्यन्ताभावो न भवेत्, अत्यन्ताभावस्य प्रतियोगी न भवेत्, अत्यन्ताभावस्य अप्रतियोगी भवेत्। अत्यन्ताभाव अप्रतियोगित्वं व्यापित्वम् इति अस्माभिरुक्तम्। तत्र भाष्यकारैः कथं व्यवहृतम् अस्ति? व्योमवत् सर्वव्यापित्वम् इति उक्तम्। तत्र व्योमवत् इति यः दृष्टान्तः अस्ति सः परस्य सम्मतः। नैयायिकादीनां मते व्योमस्य विभुत्वं स्यात्, सर्वव्यापित्वं स्यात्। अस्माकं तु मते तन्नास्ति। यतोहि आत्मन आकाशः सम्भूतः इत्यादि श्रुत्या आकाशस्य उत्पत्तिरङ्गीक्रियते अस्माभिः, तस्य सर्वगतत्वं नाङ्गीक्रियते इति स्थितिः। तदेव भामतीकाराः वदन्ति व्योमवत् इति च दृष्टान्तः परसिद्धः, तार्किकाणां सिद्धो वर्तते। अस्मन्मते तस्यापि कार्यत्वेन अनित्यत्वात्। अस्माकं मते तु आकाशः जायते चेत् अवश्यं नश्यति, तस्य विभुत्वं वा अपरिच्छिन्नत्वं वा नास्ति इति स्थितिः। पश्यन्तु, अत्र कानिचन विशेषणानि सन्ति खलु। कूटस्थनित्यं, सर्वव्यापी, सर्वविक्रियारहितम्। अनेन चतुर्विधं क्रियाफलं वर्तते खलु, तत्सर्वम् अत्र अशरीरत्वाख्ये मोक्षे नास्ति इति बोध्यते। पश्यन्तु, कूटस्थनित्यम् इति निर्वर्त्य कर्मताम् अपाकरोति। तत्र किञ्चित् संस्कार्यं स्यात्, किञ्चित् प्राप्यं स्यात्, किञ्चित् विकार्यं स्यात्, किञ्चित् निर्वर्त्यं स्यात्। कर्मजन्यं फलम् एतेषु चतुर्षु अन्यतमं भवति। इदं तु तथा न इति वक्तव्यम्। इदं संस्कार्यम् अपि न, प्राप्यम् अपि न, विकार्यम् अपि न, निर्वर्त्यम् अपि न इति वक्तव्यम्। तद्बोधयितुम् एकैकं विशेषणं प्रयुक्तम् अस्ति भगवत्पादैः इति व्याख्यानं भामती ग्रन्थे उपलभ्यते। पश्यन्तु, अत्र च कूटस्थनित्यम् इति निर्वर्त्य कर्मताम् अपाकरोति। अनेन विशेषणेन अशरीरत्वाख्यस्य मोक्षस्य निर्वर्त्यत्वं नास्ति इति उच्यते। सर्वव्यापी इति प्राप्यकर्मताम्
अपाकरोति इति शेषः। सर्वव्यापी यः वर्तते सः प्राप्तुं शक्यते वा? यत् पूर्वं पश्यन्तु, ग्रामः प्राप्तुं शक्यते, पूर्वम् अप्राप्तः ग्रामः मया प्राप्तुं शक्यते, इदं तु नित्यप्राप्तं वर्तते, सर्वव्यापी वर्तते, तर्हि कथं तस्य प्राप्तिः स्यात्? अतः सर्वव्यापित्वमस्ति इति कथनादेव अस्य प्राप्यकर्मता नास्ति इति अवगन्तुं शक्यते। एवमेव सर्वविक्रियारहितम् इति विकार्यकर्मताम् अपाकरोति। विकार्यत्वम् अपि अस्य नास्ति, विक्रियारहितमिति खलु उक्तं, तर्हि विकारः कोऽपि तत्र नैव भवति इति आशयः। निरवयवम् इति संस्कार्यकर्मताम्, इदमशरीरत्वं संस्कार्यमपि न इति उच्यते। कुतः? निरवयवत्वात्। संस्कारो नाम गुणस्य आधानं वा कर्तव्यं, दोषस्य अपनयः वा कर्तव्यः खलु। गुणाधानेन वा स्यात्, दोषापनयेन वा स्यात् संस्कारः इत्युच्यते। किन्तु सः संस्कारः सावयवे पदार्थे एव भवितुम् अर्हति, निरवयवे संस्कारो न भवितुम् अर्हति इति अग्रिमया पङ्क्त्या उच्यते। पश्यन्तु, व्रीहीणां खलु प्रोक्षणेन संस्काराख्यः अंशः यथा जन्यते, नैवं ब्रह्मणि कश्चिदंशः क्रियाधेयः अस्ति अनवयवत्वात् अनंशित्वादित्यर्थः। व्रीहीन् प्रोक्षति इति कश्चित् विधिः, व्रीह्युद्देशेन प्रोक्षणं विधीयते अनेन विधिना। प्रोक्षणेन किं भवति इत्युक्ते अदृष्टः संस्कारः व्रीहिषु जायते इति उच्यते। एवमेव ब्रह्मणि यदि अवयवाः स्युः तर्हि ब्रह्मणः अपि संस्कार्यत्वम् आपतेत्। ब्रह्मणि कश्चिदंशः क्रियया आधातुं शक्येत अथवा क्रियया वारयितुं वा शक्येत। यदि अंशाः स्युः तर्हि किन्तु ब्रह्म निरवयवं तस्य अंशाः न सन्ति, अतः अनंशत्वादेव हेतोः ब्रह्मणि संस्कार्यत्वं नास्ति इति उच्यते। तर्हि चतुर्भिः विशेषणैः संस्कार्यत्वम्, आप्यत्वं, निर्वर्त्यत्वम्, अन्यत् किं विकार्यत्वं नास्ति इति सूचितम्। इतः परम् अशरीरत्वं कीदृशं? पुरुषार्थः सः इति तस्य पुरुषार्थत्वं ज्ञापनीयं किल। तदर्थम् एकं विशेषणं भगवत्पादैः प्रयुक्तं नित्यतृप्तमिति। पुरुषार्थतामाह। पश्यन्तु, इमानि सर्वाणि अपि कस्य विशेषणानि सन्ति इति न विस्मर्तव्यं। ब्रह्मभावस्य, अशरीरत्वस्य, मोक्षस्य इमानि विशेषणानि सन्ति, सम्यक् जानन्तु। तर्हि पुरुषार्थत्वं तत्र अस्ति वा? अस्ति इति उच्यते। पुरुषार्थतामाह नित्यतृप्तमिति। इदं नित्यं तृप्तं वर्तते। का नाम तृप्तिः? अत्र नित्यतृप्तिः वर्तते वा इत्युक्ते तत्र उच्यते तृप्त्या दुःखरहितं सुखम् उपलक्षयति। तृप्तिः इत्यनेन किं विवक्षितं? दुःख असंस्पृष्टं सुखं। कदाचित् इदानीं बन्धावस्थायामपि अस्माकं क्षणिका तृप्तिः स्यात्, किन्तु तद्यत् सुखं वर्तते तद् दुःखसम्मिश्रितं सुखं वर्तते। अशरीरत्वाख्यं यत् सुखं वर्तते तत्र दुःखस्य संश्लेषः केनचिदपि अंशेन नास्ति। तृप्त्या दुःखरहितं सुखम् उपलक्षयति। का नाम तृप्तिः? क्षुद्दुःखनिवृत्तिसहितं हि सुखं तृप्तिः। तत्र क्षुत् वर्तते, बुभुक्षा वर्तते, किमपि न अवगम्यते, अतः किञ्चित् दुःखं जायते। तर्हि तादृशं दुःखं यत्र नास्ति तादृशं यत् सुखं तदेव तृप्तिः इति उच्यते। इदं तु नित्यतृप्तम् इति उच्यते। अशरीरत्वाख्यः मोक्षः नित्यतृप्तः। नित्यतृप्तत्वं वर्तते इत्युक्ते दुःखस्य संश्लेषः नास्त्येव। अस्तु, इदं नित्यतृप्तं भवतु नाम, किन्तु तत् प्रकाशते चेदेव खलु पुरुषार्थत्वं। ज्ञायमानं सुखं पुरुषार्थः। इदम् अयमेकः प्रमेयविशेषः सर्वैः ज्ञातव्यः। सुखं पुरुषार्थः, सुखं पुरुषार्थः इति उच्यते खलु। अज्ञायमानं सुखं पुरुषार्थो भवति वा, ज्ञायमानं सुखं पुरुषार्थो भवति वा? सम्यक् आलोच्यते चेत् इदम् अवगन्तुं शक्नुमः। ज्ञायमानं सुखं पुरुषार्थः। भोः, भवता किञ्चित् भुज्यतां, सुखं तु न किञ्चित् कर्म क्रियतां, सुखं भवति, किन्तु भवान् न ज्ञातुं शक्नोति इति यदि स्थितिः, तर्हि तादृशं सुखं मम मास्तु इति वदेयुः जनाः। सुखम् अपेक्षितम् इत्युक्ते तद्विषयकं ज्ञानं भवति इति कृत्वा। सुखं तु लभ्यते, नैव त्वया ज्ञातुं शक्यते चेत् तादृशं सुखम् इच्छसि किं त्वम् इति प्रश्नः क्रियताम्।
नैव अपेक्षितम् इति वदिष्यन्ति जनाः। ज्ञायमानस्य सुखस्यैव पुरुषार्थत्वमस्ति। अज्ञायमानं सुखं पुरुषार्थो न, अज्ञायमानं दुःखम् अपुरुषार्थोऽपि न। सुखं वा भवतु, सुखस्य पुरुषार्थत्वं ज्ञायमानस्य सतः, दुःखस्य अपुरुषार्थत्वं ज्ञायमानस्य सतः इति अत्र ज्ञातव्यं। तदेव अग्रे वदन्ति, सुखरूपम् अस्ति किन्तु न ज्ञायते चेत् किं प्रयोजनम्, अतः ज्ञायते अपि इति बोधयितुं स्वयं ज्योतिष्त्वम् अस्ति इति निरूप्यते। पश्यन्तु, सुखञ्च अप्रतीयमानं न पुरुषार्थः इत्यत आह स्वयं ज्योतिरिति। तर्हि सुखमपि अस्ति, स्वप्रकाशरूपत्वमपि अस्ति, अतः सुखम् अस्ति प्रकाशो न भवति इति न, सुखं स्वयमेव प्रकाशते इति स्थितिः। तर्हि एतावत्पर्यन्तं स्वमतानुरोधेन मोक्षः कः इति निरूपितं वर्तते। पश्यन्तु, तदेवं स्वमतेन मोक्षाख्यं फलं नित्यं श्रुत्यादिभिः उपपाद्य क्रियानिष्पाद्यस्य तु मोक्षस्य अनित्यत्वं प्रसञ्जयति। इयं प्रधाना युक्तिः। उपासना विषयक कार्यजन्यः मोक्षः त्वया अङ्गीक्रियते पूर्वपक्षिणा चेत् तादृशस्य मोक्षस्य अनित्यत्वमेव स्यात् इति प्रधाना युक्तिः स्मर्तव्या। स्वकीयमतेन मोक्षस्य नित्यत्वं परमत्वं च व्यवस्थाप्य श्रुतिभिः व्यवस्थाप्य इदानीं पूर्वपक्षिणा यादृशः मोक्षः उक्तः तत्र अनित्यत्वं वर्तते इति दोषम् आपादयन्ति भाष्यकाराः इति अत्र संगतिः लिखिता वर्तते। तदेवं स्वमतेन मोक्षाख्यं फलं नित्यं श्रुत्यादिभिः उपपाद्य क्रियानिष्पाद्यस्य तु मोक्षस्य अनित्यत्वं प्रसञ्जयति। अनित्यत्वप्रसङ्गम् आपादयति इत्युक्ते दोषोद्भावनं करोति इति यावत्। तद्यदि इति किमस्ति मूले? तद्यदि कर्तव्यशेषत्वेन उपदिश्येत तेन च कर्तव्येन साध्यश्चेन् मोक्षः अभ्युपगम्येत अनित्यः एव स्यात् इति वर्तते भाष्ये। किन्तु इदानीं पूर्वपक्षं स्मरन्तु। पूर्वपक्षिणा किमुक्तमासीत् इत्युक्ते एतादृश अपूर्वजन्यः मोक्षः चेत् तत्र बाधो भवति खलु। इत्युक्ते यत् कृतकं तदनित्यम् इति अनुमानेन अस्माभिः तादृशस्य अनित्यत्वं साधयितुं शक्यते खलु इति सिद्धान्तिना तत्काले अपि आक्षेपः कृतः आसीत्। किन्तु पूर्वपक्षी तस्य आक्षेपस्य समाधानं कृतवान् आसीत्। यद्यपि उपासना विषयक कार्यजन्यः मोक्षः तथापि कृतकत्वेन अनित्यः अनुमातुं न शक्यते आगमबाधितत्वात्। आगमेन उक्तं खलु एतादृशः इत्युक्ते उपासना विषयक कार्यजन्यश्चेदपि मोक्षः नित्यः इति आगमेन उक्तं किल। तर्हि कृतकत्वेन अनित्यत्वानुमानम् आगमबाधितम् इति पूर्वपक्षिणा तत्रैव उक्तमासीत्। इदानीं कथं भवता उच्यते अनित्यं स्यात्, आगमबाधः अस्ति खलु इति प्रश्नः पूर्वपक्षिणां। तत्र सिद्धान्तिना उत्तरम् उच्यते अत्र आगमबाधः कोऽपि नास्ति, अस्माभिः व्यवस्था उक्ता अस्ति। का व्यवस्था इति स्मर्तव्यं। कर्मजन्यफलस्य नित्यत्वबोधिकाः श्रुतयः कुत्रचित् उपलभ्यन्ते। कर्मजन्यस्य फलस्य अनित्यत्वं बोधयितुम् अपि तद्यथेह कर्मचितो लोकः क्षीयते इत्यादि श्रुतयः उपलभ्यन्ते। द्वयोः श्रुत्योः परस्परं विरोधः अस्ति। किं क्रियतां बलाबलविचारः कर्तव्यः। कस्याः श्रुतेः प्राबल्यमस्ति इति निर्धारणीयं। कथं निर्धारयितुं शक्यते? तर्कस्य साहाय्यं तत्र स्वीकर्तव्यं। श्रुत्योः विरोधे न्यायोपबृंहितश्रुतिः प्रबला इति मर्यादा वर्तते शास्त्रकाराणां। तथा च किमागतं? न्यायसहकृतश्रुतिः न्यायरहितश्रुत्यपेक्षया प्रबला इति अस्माभिः व्यवस्था कृता अस्ति खलु। तर्हि यत् कृतकं तदनित्यम् इत्यादि न्यायसहकृता श्रुतिः का भवति? तद्यथेह कर्मचितो लोकः क्षीयते एवमेव मूत्रपुण्यचितो लोकः क्षीयते इति श्रुतिः। तर्हि इयमेव प्रबला। कस्याः श्रुतेः संकोचरूपं बाधं करोति इत्युक्ते कर्मजन्यफलस्य नित्यत्वं बोधयितुं याः श्रुतयः पूर्वपक्षिणा उपन्यस्ताः तासां श्रुतीनां संकोचरूपं बाधं करोति। संकोचः क्रियते तत् आपेक्षिकं नित्यमित्युच्यते। तत्र विष्णुपुराणवचनम् अपि प्रमाणत्वेन उदाहृतम्। आभूतसंप्लवस्थानम् अमृतत्वं हि भाष्यते।
भूतसंप्लवपर्यन्तं या अवस्थितिः सा एव अमृतत्वपदेन उच्यमाना अस्ति। इदं तु आपेक्षिकम् अमृतत्वं, पारमार्थिकम् अमृतत्वं न। अतः आगमबाध कृतकत्वेन अनित्यत्वम् अनुमेयं, तत्र आगमबाधो भवति इति त्वया यदुक्तं तदस्माभिः प्राक् एव परिहृतं वर्तते इति स्मारयन्ति भामतीकाराः। पश्यन्तु, क्रियानिष्पाद्यस्य तु मोक्षस्य अनित्यत्वं प्रसञ्जयति तद्यदि इति। न च आगमबाधः आगमस्य उक्तेन प्रकारेण उपपत्तेः। नित्यत्वबोधकः यः आगमः वर्तते तस्य उक्तेन प्रकारेण उपपत्तिः वक्तुं शक्यते। उक्तः प्रकारः कः? संकोचं स्वीकृत्य आपेक्षिकं नित्यत्वबोधकः सः आगमः इति स्वीकर्तुं शक्यते। किञ्च पश्यन्तु, युक्त्या खण्डनीयम् इत्यस्य अपेक्षैव नास्ति। साक्षात् श्रुतयः तव मतस्य खण्डनं कर्तुं समर्थाः सन्ति। श्रुत्या एव त्वदीयं मतम् अशुद्धम् इति साक्षात् उच्यते। तदर्थं संगतिं लिखन्ति भामतीकाराः। अपि च ज्ञानजन्य अपूर्वजनितः मोक्षः नैयोगिकः इत्यस्य अर्थस्य सन्ति भूयस्यः श्रुतयः निवारिकाः इत्याह। अपि च ब्रह्मवेद इति। भोः, मया तु महता प्रयासेन युक्त्यादि कथन पुरस्सरं तव खण्डनं कर्तव्यम् इति नास्ति। भवता यदुक्तं, भवता किमुक्तम्? उपासनेन अपूर्वं जायते, अपूर्वं मोक्षं जनयिष्यति। ज्ञानपदेन उपासनात्मकं ज्ञानं विवक्षितं। ज्ञानजन्य अपूर्वजनितः मोक्षः सः नैयोगिकः। नियोगः इत्युक्ते अपूर्वं, नैयोगिकः इत्युक्ते ततः प्रभवति इति कृत्वा नैयोगिकः। नैयोगिकः मोक्षः इति यत् उक्तं तस्य अर्थस्य वारणार्थं साक्षात् श्रुतयः प्रभवन्ति, ताः क्रमेण उदाह्रियन्ते। पश्यन्तु, ज्ञानजन्य अपूर्वजनितो मोक्षः नैयोगिकः इत्यस्य अर्थस्य सन्ति भूयस्यः श्रुतयः निवारिकाः इत्याह। अपि च ब्रह्मवेदेति। पश्यन्तु, किञ्च एतादृशस्य अपूर्वस्य विद्योत्पत्तौ अपि उपयोगो नास्ति, अविद्यानिवृत्तौ अपि उपयोगो नास्ति इति एतत् प्रदर्शयितुम् अन्याः अपि श्रुतयः उदाहृताः सन्ति। अविद्याद्वय प्रतिबन्ध अपनय मात्रेण च विद्यायाः मोक्षसाधनत्वं न स्वतः अपूर्व उत्पादेन वा इत्यत्रापि श्रुतिः उदाहरति। किञ्चित् पङ्क्तौ शोधनं क्रियताम्। न स्वतः अपूर्व उत्पादेन वा इति अपेक्षितम्, अपूर्व उत्पादेन च इति मुद्रितं वर्तते। कृपया परिष्कुर्वन्तु। अविद्याद्वयम् अस्माभिः ज्ञायते। एका मूला विद्यास्थानीया, अपरा पूर्वभ्रमजनितसंस्कारः। एतादृश अविद्याद्वयं प्रतिबन्धकं वर्तते। एतादृशस्य प्रतिबन्धस्य अपनयनं क्रियते केन? विद्यया क्रियते। तर्हि तावता एव विद्यायाः मोक्षसाधनत्वं वर्तते, न तु स्वतः। इत्युक्ते विद्या मोक्षं जनयति इति न, अपूर्व उत्पादनद्वारा मोक्षं प्रति प्रयोजिका इत्यपि न इति बोधयितुं श्रुतयः सन्ति। त्वं हि नः पिता योऽस्मान् अविद्यायाः परं पारं तारयिष्यति। कुत्र अस्ति इयं श्रुतिः? छान्दोग्ये वर्तते, 8मे अध्याये प्रायः। त्वं हि नः पिता योऽस्माकम् अविद्यायाः परं पारं तारयसि। श्रुतं ह्येव मे भगवदृशेभ्यः तरति शोकमात्मविदिति। सोऽहं भगवः शोचामि तं मा भगवान् शोकस्य पारं तारयतु। तस्मै मृदितकषायाय तमसः पारं दर्शयति भगवान् सनत्कुमारः इति छान्दोग्ये 8मे अध्याये प्रसिद्धं प्रकरणं वर्तते। तत्रत्याः श्रुतयः अत्र प्रमाणत्वेन उदाहृताः सन्ति। अस्तु, न केवलम् अस्मिन् अर्थे श्रुत्यादयः प्रमाणत्वेन स्वीकर्तव्याः, तत्र नैयायिकानां सूत्रमपि एकं वर्तते। तदपि सूत्रमत्र प्रमाणत्वेन वक्तुं शक्यते। पश्यन्तु, पङ्क्तिं पठामि, अत्यन्तं सरलः विचारः। न केवलम् अस्मिन् अर्थे श्रुत्यादयः, अपि तु अक्षपादाचार्यसूत्रमपि न्यायमूलम् अस्ति इत्याह। तथा चाचार्यप्रणीतम् इति। एकस्मिन् प्रमेये साधनीये एकं प्रमाणमस्ति चेदपि पर्याप्तम्, अस्माकं सन्तोषः एव।
किन्तु एकं वस्तु साधयितुं बहूनि प्रमाणानि सन्ति चेत् किं वारयामः वयम्? अवश्यं दृढं प्रमात्मकं ज्ञानं जायेत खलु। अतः केवलं श्रुतिः यद्यपि पर्याप्ता, तथापि तत्र महर्षिणा गौतमेनापि एकं सूत्रं प्रणीतं खलु, तत्रापि अयमेव अर्थः उपनिबद्धो वर्तते। अविद्या अपनयमात्रेण तत्र मोक्षसिद्ध्यति, अन्यत् किमपि कर्तव्यं नास्ति इति बोधयितुम् अक्षपाद आचार्यसूत्रम्, अक्षपादः भगवान् गौतमः, तेन प्रणीतं न्यायमूलं सूत्रं किं वर्तते पश्यन्तु। अस्तु, तत् सूत्रं तु अग्रे आगच्छति। तत्र प्रसङ्गात् आचार्यो नाम कः इति भामतीकाराः निरूपयन्ति। आचार्यप्रणीतं सूत्रम् इति उक्तं किल, कः आचार्यः इत्युच्यते? आचार्यश्च उक्तलक्षणः पुराणे। अयं प्रसिद्धः श्लोकः। प्रायः ये परीक्षायां भागं गृह्णन्ति तत्र अङ्कद्वयात्मकप्रश्नत्वेन अवश्यम् इमं श्लोकं पूरयत, आचार्यस्य लक्षणं लिखत इति किञ्चित् पृच्छन्ति। पश्यन्तु, आचिनोति च शास्त्रार्थम् आचारे स्थापयत्यपि स्वयमाचरते यस्मात् आचार्यस्तेन चोच्यते। आचिनोति च शास्त्रार्थम्, शास्त्रस्य अर्थं प्रथमतः स्वयं सम्यक् जानाति, संप्रदायानुसारेण गुरुमुखात् अध्ययनं कृत्वा ब्रह्मचारिभिः सह मननादिकं कृत्वा कालक्रमेण सम्यक् जानाति। इदमेव आचिनोति, सञ्चिनोति इत्यर्थः। अस्तु, स्वयम् आचरते, स्वस्य अनुष्ठानमपि अपेक्षितं, शिष्याणाम् आचारे स्थापयत्यपि। एतादृशं कर्मत्रयं यः करोति स एव आचार्यपदाभिधेयो भवति इति आशयः। अत्र महान् विचारः कोऽपि नास्ति। आचार्यश्च उक्तलक्षणः पुराणे, आचिनोति च शास्त्रार्थम् आचारे स्थापयत्यपि इत्युक्ते शिष्याणाम् आचारे स्थापयति, स्वयमाचरते यस्मात् आचार्यस्तेन चोच्यते। तर्हि प्रकृते कः आचार्यः? गौतमाचार्यः अत्र विवक्षितः अस्ति। तेन हि प्रणीतं सूत्रं किम्? इदं नैयायिकानां सूत्रं वर्तते, स्मरन्तु। दुःखजन्म प्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायादपवर्गः। अपवर्गः कथं भवति इति बोधयितुम् इदं सूत्रं नैयायिकानां। पश्यन्तु, तत्र इदं ज्ञातव्यं, दुःख जन्म प्रवृत्ति दोष मिथ्याज्ञानानि इति पञ्च अत्र निर्दिष्टानि सन्ति। मिथ्याज्ञानम् इत्युक्ते अविद्या, अज्ञानं, माया इति अस्माभिः यदुच्यते तत्। मिथ्याज्ञानम् अस्ति इति कृत्वा दोषो जायते। दोषः इत्युक्ते रागद्वेषादिः। रागद्वेषादिरूपः दोषः अस्ति चेत् प्रवृत्तिर्भवति, इत्युक्ते धर्माधर्मादिकं जायते। तदस्ति चेत् जन्म भवति, जन्म अस्ति चेत् दुःखं भवति। तर्हि पूर्वं पूर्वं कार्यं वर्तते, उत्तरम् उत्तरं कारणं वर्तते। अज्ञानं रागद्वेषादेः कारणं, रागद्वेषादिकं धर्मादेः कारणं, धर्माधर्मौ जन्म प्रतिकारणं, जन्म दुःखं प्रतिकारणं। दुःखं न भवेत् चेत् किं भवेत्? कारणनाशेन कार्यनाशः अपेक्षितः इति अग्रे बोधयन्ति। अत्यन्तं सरलः विचारः। तेन हि प्रणीतं सूत्रं दुःखजन्म प्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायादपवर्गः इति। पाठापेक्षया कारणम् उत्तरं कार्यञ्च पूर्वं। तर्हि दुःखजन्म इति अस्ति, तत्र दुःखम् इति कार्यं, तस्य कारणं किं? जन्म। जन्म इति यदा कार्यं तदा कारणं किं? प्रवृत्तिः इति। पाठापेक्षया कारणम् उत्तरं कार्यञ्च पूर्वं। कारणापाये कार्य अपायः। कारणे नष्टे सति कार्यमपि नश्यति। उदाहरणं किं? कफापाये इव कफोद्भवस्य ज्वरस्य अपायः। कस्यचित् महान् कफः वर्तते, तत्प्रयुक्तः ज्वरः अपि आगतः। इदं ज्वरस्य प्रशमनार्थं पृथक् औषधमपेक्षितं वा? कफस्य निवारणं क्रियतां, तत्प्रयुक्तस्य ज्वरस्यापि निवारणं भवति। कारणे नष्टे सति कार्यम् अपि नश्यति। कफापाये इव कफोद्भवस्य ज्वरस्य अपायः। तथा च प्रकृते किं? जन्मापाये दुःखापायः। जन्म नास्ति चेत् दुःखं न भवति। अस्तु, जन्म कथं न भवेत्? प्रवृत्त्यपाये जन्मापायः। धर्माधर्मौ न स्तः चेत् जन्मापि न भवति। अस्तु, धर्माधर्मादिकं भवत्येव खलु इति चेत् न। दोषापाये प्रवृत्त्यपायः। दोषो नास्ति, रागद्वेषादिकं नास्ति चेत् धर्माधर्मौ न उत्पद्येते। दोषापाये प्रवृत्त्यपायः।
अस्तु रागद्वेषादिस्तु भवत्येव खलु इति चेत् न, अज्ञानमस्ति चेत् तद्भवति, अज्ञानं नास्ति चेत् न भवति। मिथ्याज्ञानापाये दोषापायः, इदं यत् मिथ्याज्ञानं तदेव अविद्या इति अस्माभिरुच्यते। पश्यन्तु, मिथ्याज्ञानं च अविद्या। अत्र पङ्क्तिशोधनम् अस्ति। रागाद्युपजननक्रमेण दृष्टेनैव संसारस्य परमं निदानं मूलकारणम् इयम् अविद्या। कथं रागादिकं जनयति, रागश्च तत्र प्रवृत्तिं जनयति, प्रवृत्तिः जन्म जनयति, जन्म दुःखं जनयति, एवं रूपेण संसारस्य मूलकारणं परमं निदानं वर्तते इयम् अविद्या। सा च अविद्या कथं नश्यति इति उच्यते। सा च तत्त्वज्ञानेन ब्रह्मात्मैकत्वविज्ञानेन अवगतिपर्यन्तेन विरोधिना निवर्त्यते। ततः अविद्यानिवृत्त्या ब्रह्मस्वरूपाविर्भावो मोक्षः, न तु विद्याकार्यः तज्जनित अपूर्वकार्यो वा इति सूत्रार्थः। विद्या मोक्षं जनयति इति न, विद्या किं करोति, अविद्यां निवर्तयति। तावता मोक्षस्य स्वरूपाविर्भावो भवति। मोक्षे अविद्या कार्यत्वं नास्ति, विद्या कार्यत्वं मोक्षे नास्ति। विद्या जनित अपूर्वेणापि मोक्षो न जायते इति पश्यन्तु। अस्मिन् अर्थे न्यायसूत्रमपि प्रमाणं वक्तुं शक्यते, किन्तु इदं स्मर्तव्यं। न्यायसूत्रं कस्मिन् अंशे प्रमाणं पश्यन्तु, तद् लिखन्ति सर्वांशेन। तेषां मते मिथ्याज्ञानं कीदृशं वर्तते इति अस्माभिः न स्वीक्रियते। तत्त्वज्ञानान् मिथ्याज्ञानापायः इति एतावन्मात्रेण सूत्रोपन्यासः। अस्माभिः इदं सूत्रं प्रमाणत्वेन उदाहृतं, किन्तु कस्मिन् अंशे प्रामाण्यम् अस्माभिरङ्गीक्रियते। तत्त्वज्ञानात् किं भवति, मिथ्याज्ञानस्य अपायो भवति। इदं बोधयितुं सूत्रम् उपन्यस्तं वर्तते। तेषां मते, नैयायिकानां मते मोक्षस्वरूपं कीदृशं वर्तते, तत्त्वज्ञानस्य स्वरूपं कीदृशं वर्तते, मिथ्याज्ञानस्य स्वरूपं कीदृशं वर्तते, एतत् सर्वम् अस्माकं न अङ्गीक्रियते। तत्त्वज्ञानान् मिथ्याज्ञानापायः इति एतावन्मात्रेण सूत्रोपन्यासः, न तु अक्षपादसम्मतं तत्त्वज्ञानमिह सम्मतं। तेषां मते तत्त्वज्ञानम् इत्युक्ते षोडश पदार्थानां तत्त्वज्ञानं, तद्वति तत्प्रकारकज्ञानम् अपेक्षितं। तत्तु तादृशं तत्त्वज्ञानं वा, तैः यादृशः मोक्षः दुःखध्वंसरूपः मोक्षः अङ्गीक्रियते, ते पदार्थाः नाङ्गीक्रियन्ते। किम् अङ्गीक्रियते, तत्त्वज्ञानात् मिथ्याज्ञानस्य अपायो भवति। एतद् बोधयितुम् इदं सूत्रम् अस्माभिः प्रमाणत्वेन उपन्यस्तं वर्तते। पश्यन्तु, तत्त्वज्ञानान् मिथ्याज्ञानापायः इत्येतावन्मात्रेण सूत्रोपन्यासः, न तु अक्षपादसम्मतं तत्त्वज्ञानम् इह सम्मतम्। तदनेन आचार्यान्तरसंवादेन अयमर्थः दृढीकृतः। केवलं दृढीकरणार्थम् अन्यदीयं सूत्रम् अपि अस्माभिः प्रमाणत्वेन उक्तं वर्तते। स्यादेतत् इत्यारभ्य नूतनः पूर्वपक्षः आरभ्यते। तं भागं श्वः पश्यामः। अद्यतनपाठे कोऽपि प्रश्नः अस्ति चेत् अवश्यं प्रष्टुम् अर्हन्ति इति विनिवेद्य विरमामि। आचार्यः नमो नमः। सुखं तु सर्वदा ज्ञायमानं भवति, अज्ञायमानं ज्ञायमानं सुखम् इति कथम् एकवारं? न, अस्माकं मते सुखं ज्ञायमानमेव भवति। सुखम् इति किमुच्यते, अस्ति चेत् ज्ञायते एव इति स्थितिः। ज्ञातैकसत्ताकं सुखं भवति, तस्य सत्ता अस्ति चेत् तद् ज्ञायते एव इति। तत्र किमर्थं तथा उक्तम् इत्युक्ते, स्वयं ज्योतिः इति पदस्य सार्थक्यं वदन्ति। केवलं यदि प्रकाशस्वरूपं भूतं सुखं तन्न स्यात् तर्हि कदाचित् अज्ञायमानमपि तिष्ठेत्। तर्हि अज्ञायमानं सुखं पुरुषार्थो न भवति खलु। अतः तस्य ज्ञानमपि भवति इति बोधयितुं स्वयं ज्योतिष्त्वम् अपि विशेषणत्वेन उक्तमस्ति इति भामतीकारैः लिखितम्। अस्माकं मते सुखं ज्ञायमानमेव भवति, अस्ति चेत् ज्ञायते एव, न ज्ञायते इत्युक्ते नास्ति इत्यर्थः। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्तायस्य इते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।